आत्मलिंगाय नमः। ओम परमाय नमः। ओम परमलिंगाय नमः। ओम एतत् सोमस्य सूर्यस्य सर्वलिंगग्रस्थापयति पाण्मन्त्रं पवित्रं सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवेनाति भवे भवस्वमाम् भवोद्भवाय नमः। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः करविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतमनाय नमो मनोन्मनाय नमः। अघोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अष्टरुद्ररूपेभ्यः। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। रदन्तरत्नञ्चाभिधात्तपसोऽध्यजायत ततो रात्रियजायत ततः समुद्रो अर्णवः समुद्रादर्णवादिसंवत्सरो अजायत। अहोरात्राणि विदधद्विश्वस्य मिषतो वशे सूर्या चन्द्रमसो गाता यथा पूर्वमकल्पयत। दिवं च पृथिवीं चान्तरिक्षमतो स्वाहा संसविद्यवसे वृषन्नग्ने विश्वान्यः विलस्पदसमिध्यसौन्याभरा सङ्गच्छध्वं संवदध्वंसं वमनां जलदां देवाभागि यथा पूर्वे सिन्धानानापवादते समानो मन्त्रसमितिः समाने समानं मलबृहत्पदेषां समानं मन्त्रमधुरन्त्रेव समानिनो अविषा आधोवि समाने वाकोदिः समाना हृदयादिवः समानमस्तवो मनो यथा आवस्सुतः भवे तच्छंजोरावणीमहे गातुं यज्ञाय गातुं यज्ञपदगे दैवे स्वस्तिरस्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिनादुभेषजं सन्नो अस्तुर्गुरुदेशं वजुष्पदे। ॐ शान्तिः शान्ता पृथिवी शिवमन्तरिक्षञ्जोर्नो वेद्यभजन्नो अस्तो शिवादिशः प्रदिश उद्दिशो न आपो विश्वतः परिपान्तु सर्वतः शान्तिः शान्तिः। हर हर काल हर कर्म हर कंठ हर दुरित हर दुःख हर सर्वरोग हर सर्वदारिद्र्य हर सर्वपापपरिहार हर ओम हर हर शान्तिः पुष्टिस्तुष्टिः शास्तो पुण्यफलप्राप्तिरस्तो अमृताभिषेको अस्तो भद्रं नो अभिवादयमनः। ओम